ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओङ्कारं ममलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम् सेतुबन्दे तु रामेशं नागेशं दारुकावणे वाराणस्यं तु विश्वेशं त्रम्बकं गौतमीदडे हिमालये तु केदारं धृष्णे तं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठिन् नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यदि ॐ सौराष्ट्रिसोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओङ्कारं ममलेश्वरं परल्यम वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुवन्दे तु रामेशं नागेशं दारुकावणे वाराणस्यां तु विश्वेशं द्रम्बकं गौतमीदने हिमालये तु केदारं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठिन्दरः सप्तजन्म कृतं पापं स्मरणेन विनशियदि ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनं भुज्जैन्यं महाकालम् ओङ्कारं ममलेश्वरं परल्यं वैद्यनाथं च डाकिन्यं भीमशङ्करं सेतुवन्देतु रामेशं नागेशं दारुकावणे वाराणस्यां तु विश्वेशं द्रम्बकं गौतमी तडे हिमालये तु केदारं दृष्णेतं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठिन्नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यधिम् ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यं महाकालम् ओङ्कारं ममलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुवन्दे तु रामेशं नागेशं दारुकावणे वाराणस्यां तु विश्वेशं त्रम्बकं गौतमी हिमालये तु केदारं दृष्णेदं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठिन्दरः सप्तजन्म कृतं भावं स्मरणेन विनश्यति ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओङ्कारं ममलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम् सेतुबन्दे तु रामेशं नागेशं दारुकावने वाराणस्यं विश्वेशं द्रम्बकं गौतमीतटे हिमालये तु केदारं दृष्णेतं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रादा पठिन्नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यधि ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यं महाकालम् ओङ्कारं ममलेश्वरम् परल्यां वैद्यनाथं च डाकिन्यं भीमशङ्करमसेतुबन्दे तु रामेशं नागेशं दारुकावणे वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमी तडे हिमालये तु केदारं तृष्णेतं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठिं नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यति ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यं महाकालम् ओङ्कारमलेश्वरं परल्यां वैद्यनाथं च डाकिन्यं भीमसङ्करं सेतुबन्देतु रामेशं नागेशं दारुकावणे वाराणश्यं दि विश्वेशं द्रम्बकं गौतमीतटे हिमालये तु केदारं दृष्तिवाल ज्योतिर्लिंगा साय प्रातः पठीं नर सप्तजन्म घत पापम स्मरण ननश्यदे ओं सौराष्ट्रे सोमनाथ श्रीशैले मल्लिकाजुन उज्जैन्यम महाकालम ओंकार ममलेम परल्याम वैद्यनाथम चाकिकिन्यम भीमशंकर सेतु बंदेतु राशं नागेशम दारुकावणे वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं दृष्णेतं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यति ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम उज्जैन्यं महाकालम् ओङ्कारं ममलेश्वरम परल्यां वैद्यनाथम चाणाकिकिन्यं भीम शेतु वंदेतु रामेश नागेश दारुकावणे वाराणस्यं तु विश्वेशं त्र्यम्बकं गौतमी दढे हिमालये तु केदारं धृष्णेदं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठिन्दरः सप्तजन्म कृतं पापं स्मरणेन विनश्यति ॐ सौराष्ट्रिसोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यं महाकालम् ओङ्कारमलेश्वरम् परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्दे तु रामेशं नागेशं दारुकावणे वाराणश्यं तु विश्वेशं त्र्यम्बकमगौतमी तटे हिमालये तु केदारं धृष्णेतं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठिं नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यति ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यं महाकालम् ओङ्कारमलेश्वरं परल्यां वैद्यनाथं च डाकिन्यं भीमशङ्करम सेतुवन्दे तु रामेशं नागेशं दारुकावणे वाराणस्यां तु विश्वेशं त्र्यम्बकमगौतमीतडे हिमालये तु केदारं दृष्णेतं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठिन्नरः सप्तजन्मघृतं स्मरणेन विनश्यति ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यं महाकालम् ओंकारं ममलेश्वरं परल्यं वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावणे वाराणस्यं तु विश्वेशं त्र्यम्बकं गौतमीतडे हिमालये तु केदारं दृष्णेतं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः भटिन्नरः सप्तजन्मा पापं स्मरण विनश्यति ॐ सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओङ्कारं ममलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावणे वाराणस्यां तु विश्वेशं द्रम्बकं गौतमीतरे हिमालये तु केदारं दृष्णेतं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठिन्नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यति ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् महाकालम महाकालम् ओङ्कारमलेश्वरं परल्यां वैद्यनाथं च डाकिन्यं भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकामणे वाराणस्यं तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं दृष्णेतं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठिन्नरः सप्तजन्माकृतं पापमस्मरणेन विनश्यदे Om Saurashtra